श्रीनारायणाष्टकम् वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भो कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसां हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ताविषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च किरीराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना
पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भोः कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद् द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याद्ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भोः कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद् द्रौपदीम् आर्तत्राणपरायणः स भगवान्
नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः। प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याद्ध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय। स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भोः कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम्। इत्युक्तोऽक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः
दुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः। प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय। स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः। सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो। यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भोः कृपाल हरे भोः पाण्डवानां सखे। क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम्। इत्युक्तोक्षयवस्त्रसंभृततनुर्योपालयद् द्रौपदीम्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो। यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो। दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं। यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः। संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः। प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय। स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः। सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्।
इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भो कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसां हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याद्ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भो कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः
यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भो कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंभृततनुर्योपालयद् द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति
वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याद्ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भो कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याद्ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्
इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भोः कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद् द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति वात्सल्यादभयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादगशोषणादगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च किरिराट् पाञ्चाल्यहल्याद्ध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्रितकरं ब्रह्मादयो भोसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भैषीरिति तस्य नक्रहनने चक्रायुधः श्रीधरो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भोः कृपाल हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष्य मामातुराम् इत्युक्तोक्षयवस्त्रसंवृततनुर्योपालयद् द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः
यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यधिङ्ग्रपङ्करजसा शापान्मुनेर्मोचितो यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं ह्योत्तानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति।